नमो तस् भगवतो अरहतो सम्मा संबुद्धस्स एवं मे सुतं एकं समयं भगवा सावत्यं व्यारति जेतवने अनाथ पिंडिकस आरामे तत्र को भगवा बिकु आमंते से बिकवोते भदंते तिते बिको भगवतो पच्चासुसुं भगवा एतद्वोचा भूतपुब्बं बिकवे देवा सुरसंगामो समुपबुल्लो अहोसि अथ को बिकवे वको देवानमिन्दो देवे तावतिं से आमंते से सचे मारिसा देवानं संगाम गतानं उपज्जय भयंवा चम्मितत्तंवा लोमहंसो वाममेव तस्मिन् समये ध्वजगं उल्लोकयात् ममन्निव ध्वजगं उल्लोकयतं यं भविष्यति भयं वा चम्मितत्तं वा लोमहंसो वासोपयिष्यति नोचे मे ध्वजगं उल्लोकयात् अथ प्रजापतिस्स देवराजस्स ध्वजगं उल्लोकयात् प्रजापतिस्स हिवो देवराजस्स ध्वजगं उल्लोकयतं यं भविष्यति भयं वा चम्मितत्तं वा लोमहंसो वासोपयिष्यति नो चे प्रजापतिस्स देवराजस्स ध्वजगं उल्लोकयात् अत वरुणस्स देवराजस्स ध्वजगं उल्लोकयात् वरुणस्स इव देवराजस्स ध्वजगं उल्लोकयतं यं भविष्यति भयं वा चम्मितत्तं वा लोमहंसो वासु पयिष्यति नो चे वरुणस्स देवराजस्स ध्वजगं उल्लोकयात् अथ ईशानस्स देवराजस्स ध्वजगं उल्लोकयात् ईशानस्स इव देवराजस्स ध्वजगं उल्लोकयतं यं भविष्यति भयं वा चम्मितत्तं वा लोमहंसो वासोपयिष्यति तं कोपनबिकवे सकस्स वा देवानमिन्दस्स ध्वजगं उल्लोकयतं वरुणस्स वा देवराजस्स ध्वजगं उल्लोकयतं ईशानस्स वा देवराजस्स ध्वजगं उल्लोकयतं
यं भविष्यति भयं वा चमितं तं वा लोमहं सुवासो पहियेतापि नोपि पहियेत तं किस्सेतु सको भिक्खवे देवानमिन्दु अवेत रागो अवेत दोषो अवेत मोहो विरुच्यं मे उत्रासि पलायेति अहं चक्खो भिक्खवे एवं वदामि सचे तुम्हाकं भिक्खवे अरण्यगतानं वा रुक्खमूलगतानं वा शून्यागारगतानं वा उपाध्येयभयं वा चम्हितत्तं वा लोमांसो वा ममेव तस्मिन् समये अनुसरेयाथ इति पिशो भगवा अरहं सम्मासंबुद्धो विद्याचरण संपन्नो सुगतो लोकविदो अनुत्तरो पुरिस धम्म सारते सत्था देव मनुष्यानं बुद्धो भगवाति ममं यो भिक्खवे अनुसृतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पयेष्यति नो चे मं अनुसरेयात् अत धम्मं अनुसरेयात् स्वाकातो भगवता धम्मो संदिट्टिको अकालिको एपासिको ओपनैको पच्चत्तं वेदितब्बो विन्योयिते धम्मं निवो भिक्खवे अनुसरतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पहिष्यति नो चे धम्मं अनुसरेयात् अथ संगं अनुसरेयात् सुपटिपन्नो भगवतो सावक संगो उजुपटिपन्नो भगवतो सावक संगो न्यायपटिपन्नो भगवतो सावक संगो सामीतिपटिपन्नो भगवतो सावक संगो यदिदं चत्तारे पुरिस युगाने अट्ट पुरिस पुग्गला एव भगवतो सावक संगो आहुनेयो पाहुनेयो दक्खिनेयो अंजलि करनीयो अनुत्तरं पुण्यकृतं लोकस्सति संगं यो भिक्खवे अनुसरतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पयेष्यति
तं किस्सेतु तथागतो विकवे अरहं सम्मा संबुद्धो वीतरागो वीतदोसो वीतमोहो अभिरु अच्चम् हि अनुत्रासि अपलायेति इदं वोच भगवा इदं वत्वा सुगतो अता परं एतदवोच सत्ता अरण्ये रुक्खमूलेवा शून्यागारेव भिक्खवो अनुसरेत संबुद्धं भयं तुम्हाक नोसिया नोचे बुद्धं सरेयाता लोकजेतं नरासभं अत धम्मं सरेयाता नियानिकं सुदेशितं नोचे धम्मं सरेयाता नियानिकं सुदेशितं अत संघं सरेयाथ पुण्याकेतं अनुत्तरं एवं बुद्धं सरंतानं दम्मं संगं च विक्खवो भयं वाचं हि तत्तं वा लोमहं सो न इष्यते एतेन सच्च वाज्येन पातु तं रतनत्रयं एतेन सच्च वाज्येन सब्बरोगो विनाशतु एतेन सच्च वाज्येन होतु ते जयमंगलम् एवं मे सुतं एकं समयं भगवा सावत्यं व्यारति जेतवने अनाथ पिंडिकस आरामे तत्र को भगवा भिक्खु आमन्तेसे भिक्खवोति भदन्ते तिते भिक्खो भगवतो पच्चासोऽसु भगवा एतद्वोच भूतपूर्वं भिक्खवे देवा सुरसंगामो समुपबुल्लो अहोसि अथ को भिक्खवे वक्को देवानमिन्दो देवे तावतिंसे आमन्तेसे सचे मारिसा देवानं संगाम गतानं उपज्जय भयं वा चम्मितत्तं वा लोमहंसो वा ममेव तस्मिन् समये धजगंगुल्लोकेयात ममन्निवो धजगंगुल्लोकयतं यं भविष्यति भांवा चम्हितत्तं वा लोमहंसो आसोपयिष्यति नोचे मे धजगं उल्लोकेयात् अथ प्रजापतिस् देवराजस् धजगं उल्लोकेयात्
प्रजापतिस हिवो देवराजस धजंगं उल्लोकयतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासुपहिष्यति नो चे प्रजापतिस देवराजस दजंगं उल्लोकयाता अत वरुणस्य देवराजस् धजंगं उल्लोकयाता वरुणस्य इवो देवराजस् धजंगं उल्लोकयतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासु पहिष्यति नो चे वरुणस्य देवराजस्य दजंगं उल्लोकयात अथ ईशानस्य देवराजस्य धजंगं उल्लोकयात ईशानस्य इवो देवराजस्य धजंगं उल्लोकयतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासुपहिष्यति तंकोपन विकवे सकस्वा देवानमिन्दस धजंगं उल्लोकयतं वरुणस्य वा देवराजस्य धजंगं उल्लोकयतं ईशानस्य वा देवराजस्य धजंगं उल्लोकयतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासोपहियेतापि नोऽपि पहियेत तं किस्येतु सको विकवे देवानमिन्दु अवेत रागो अवेत दोषो अवेत मोहो विरुचं मे उत्रासि पलायेति अहं चखो विकवे एवं वदामि सचे तुम्हाकं विकवे अरण्यगतानं वा रुखमूलगतानं वा शून्यागारगतानं वा उपाध्येयभयं वा चम्हितत्तं वा लोमहं सुवाममेव तस्मिन् समये अनुसरेयाथ इति पिशो भगवा अरहं सम्मासंबुद्धो विद्याचरण संपन्न सुगतो लोकविदु अनुत्तरु पुरिस दम्म सारते सत्था देव मनुषानं बुद्धो भगवाति ममं यो विकवे अनुसृतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासोपहिष्यति नो चे मं अनुसरेयात् अत धम्मं अनुसरेयात्।
साकातो भगवतादम्मो संदिटिको अकालिको ए पासिको ओपनाइको पाचातं वेदितब्बो विन्योईते धम्मं निवो विक्कवे अनुसरतं यं भविष्यते भयं वा चम्मितत्तं वा लोमहं सोवासो पहिष्यते नोचे धम्मं अनुसरेयात अथ संगं अनुसरेयात सुपटिपन्नो भगवतो सावक संगो उजुपटिपन्नो भगवतो सावक संगो न्यायपटिपन्नो भगवतो सावक संगो सामीति पटिपन्नो भगवतो सावक संगो यदिदं चत्तारे पुरिष युगाने अट्ट पुरिष पुग्गला एव भगवतो सावक संगो आहुनेयो पाहुनेयो दक्खिनेया अंजलि करनिया अनुत्तरं पुण्यकित्तं लोकस्सति संगं यो विक्खवे अनुसरतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पहिष्यति तं किस्सेतु तथागतो भिक्खवे अरहं सम्मा सम्बुद्धो वीतरागो वीतदोषो वीतमोहो अभीरु अच्चम्हि अनुत्रासि अपलायेति इदं वोच भगवा इदं वत्वा सुगतो अता परं एतदवोच सत्ता अरण्ये रुक्ख मूले वा शून्यागारेव भिक्खवो अनुसरेत संबुद्धं भयं तुम्हाक नोसिया नोचे बुद्धं सरेयात लोकजेट्टं नरासभं अत धम्मं सरेयात नियानिकं सुदेशितं नोचे धम्मं सरेयात नियानिकं सुदेशितं अत संघं सरेयात पुण्यकेतं अनुत्तरं एवं बुद्धं सरन्तानं धम्मं संगं च भिक्खवो भयं वा चम्हितत्तं वा लोमहं सो न हिष्यते एतेन सच्च वाज्येन पातु तं रतनत्रयं एतेन सच्च वाज्येन सब्बरोगो विनस्तु एतेन सच्च वाज्येन
होतु ते जय मंगलम् एवं मे सुतम् एकं समयं भगवा सावत्यं व्यारति जेत वने अनाथ पिंडिकस आरामे तत्र को भगवा बिकु आमंते से बिखवोते भदंते तिते बिको भगवतो पच्चासुसुं भगवा एतद्वोचा भूतपुब्बं बिकवे देवा सुरसंगामो समुपबुल्लो अहोसि अथ को बिकवे वको देवानमिन्दो देवे तावतिं से आमंते से सचे मारिसा देवानं संगाम गतानं उपज्जय भयंवा चम्मितात्तंवा लोमहंसो वा ममेव तस्मिन् समये धजगं उल्लोकेयात ममन्निव धजगं उल्लोकयतं यं भविष्यति भयंवा चम्मितात्तंवा लोमहंसो आसोपयिष्यति नोचे मे धजगं उल्लोकेयात अथ प्रजापतिस् देवराजस् धजगं उल्लोकेयात प्रजापतिस् हिवो देवराजस् धजगं उल्लोकयतं यं भविष्यति भयंवा चम्हितत्तंवा लोमहंसो आसोपयिष्यति नो चे प्रजापतिस् देवराजस् धजगं उल्लोकेयात अत वरुणस् देवराजस् धजगं उल्लोकेयात वरुणस् इव देवराजस् धजगं उल्लोकयतं यं भविष्यति भयंवा चम्हितत्तं वा लोमहंसो वासु पयिष्यति नो चे वरुणस् देवराजस् धजगं उल्लोकेयात अथ ईशानस् देवराजस् धजगं उल्लोकेयात ईशानस् इव देवराजस् धजगं उल्लोकयतं यं भविष्यति भयंवा चम्हितत्तं वा लोमहंसो आसोपयिष्यति तंकोपनबिकवे सकस्वा देवानमिन्दस् धजगं उल्लोकयतं वरुणस् वा देवराजस् धजगं उल्लोकयतं ईशानस् वा देवराजस् धजगं उल्लोकयतं यं भविष्यति भयंवा चम्मितत्तं वा
लोमहं सुवासो पहिएतापि नोपि पहिएत तं किस्सेतु सको भिक्खवे देवानमिन्दु अवेत रागो अवेत दोसो अवेत मोहो बेरुच्चम में उत्रासे पलायेते अहं चखो भिक्खवे एवं वदामि सचे तुम्हाकं भिक्खवे अरण्यगतानं वा रुक्खमूलगतानं वा शून्यागारगतानं वा उपाध्येयभयं वा संहितं वा लोमांसो वा ममेव तस्मिन् समये अनुसरेयाथ इति पिसो भगवा अरहं सम्मा संबुद्धो विद्याचरण संपन्नो सुगतो लोकविदो अनुत्तरो पुरिस धम्म सारते सत्था देव मनुष्यानं बुद्धो भगवाति ममन्यो भिक्खवे अनुसृतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पयेष्यति नो चे मं अनुसरेयात् अत धम्मं अनुसरेयात् स्वाकातो भगवता धम्मो संदिट्टिको अकालिको ए पासिको ओपनैको पच्चत्तं वेदितब्बो विन्योयिते धम्मं निवो भिक्खवे अनुसरतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पहिष्यति नो चे धम्मं अनुसरेयात् अथ संगं अनुसरेयात् सुपटिपन्नो भगवतो श्रावक संगो उजुपटिपन्नो भगवतो श्रावक संगो न्यायपटिपन्नो भगवतो श्रावक संगो सामीचिपटिपन्नो भगवतो श्रावक संगो यदिदं चत्तारे पुरिसयुगानि अट्टपुरिसपुग्गला एव भगवतो श्रावक संगो आहुनेयो पाहुनेयो दक्खिनेयो अंजलि करनीयो अनुत्तरं पुण्यकृतं लोकस्सति संगं यो भिक्खवे अनुसरतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पयेष्यति तं किस्सेतु
තථාගතෝ භික්ඛවේ අරහං සම්මා සම්බුද්ධෝ වේතරාගෝ වීතදෝසෝ වීතමෝ අභිරු අච්ඡම්හි අනුත්‍රාසි අපලායේති ඉදම් වෝච භගවා ඉදම් වත්වා සුගතෝ අතාපරං ඒතදවෝච සත්තා අරඤ්ඤේ රුක්ඛ මූලේවා සුඤ්ඤාගාරේව භික්ඛවෝ අනුස්සරේත සම්බුද්ධං භයං තුම්හාකනෝසියා නොචේ බුද්ධං සරේයාත ලෝකජෙට්ටං නරසභං අත ධම්මං සරේයාත නියානිකං සුදේශිතං නොචේ ධම්මං සරේයාත නියානිකං සුදේශිතං අත සංඝං සරේයාත පුඤ්ඤක්කෙත්තං අනුත්තරං ඒවං බුද්ධං සරං තානං ධම්මං සංඝං ච භික්ඛවෝ භයං වා චම්මි තත්තං වා ලෝමහං සෝ නයස්සතේති ඒතේන සච්ච වජ්ජේන පාතු තං රතනත්තයං ඒතේන සච්ච වජ්ජේන සබ්බ රෝගෝ විනස්සතු ඒතේන සච්ච වජ්ජේන හෝතු තේ ජය මංගලං එවං මේ සුතං ඒකං සමයං භගවා සාවත්තියං විහරති ජේතවනේ අනාථ පිණ්ඩිකස්ස ආරාමේ තත්‍ර කෝ භගවා බික්ඛු ආමන්තේසේ බික්ඛවෝති භදන්තේති තේ බික්ඛු භගවතෝ පච්චසුසුං භගවා ඒතද රෝචා භූත පුබ්බං භික්ඛවේ දේවා සුර සංගාමෝ සමුපබ්බුල්ලෝ අවෝසේ අත්ථකෝ භික්ඛවේ වක්ඛෝ දේවානමින්දෝ දේවේ තාවතිංසේ ආමන්තේසේ සචේ මාරිසා දේවානං සංගාම ගතානං උපජ්ජේය භයං වා චම්මේ තත්තං වා ලෝමහං සෝ වා මමේව තස්මින් සමයේ ධජග්ගං උල්ලෝකේයාත මමං නිවෝ ධජග්ගං උල්ලෝකයතං යං භවිස්සති භං වා චම්මේ තත්තං වා ලෝමහං සෝ ආසෝ පයිස්සති නොචේ මේ ධජග්ගං උල්ලෝකේයාත අත්ථ පජාපතිස්ස දේවරාජස්ස ධජග්ගං උල්ලෝකේයාත පජාපතිස්ස හිවෝ දේවරාජස්ස
ध्वजाङ्गं उल्लोकयतां यं भविष्यति भयं वा चं हि तत्तं वा लोमहं सुवासुपहिष्यति नो चे प्रजापतिस्य देवराजस्य दजाङ्गं उल्लोकयाता अत वरुणस्य देवराजस्य ध्वजाङ्गं उल्लोकयाता वरुणस्य इव देवराजस्य ध्वजाङ्गं उल्लोकयतां यं भविष्यति भयं वा चं हि तत्तं वा लोमहं सुवासु पहिष्यति नो चे वरुणस्य देवराजस्य ध्वजाङ्गं उल्लोकयात् अथ ईशानस्य देवराजस्य ध्वजाङ्गं उल्लोकयात् ईशानस्य इव देवराजस्य ध्वजाङ्गं उल्लोकयतां यं भविष्यति भयं वा चं हि तत्तं वा लोमहं सुवासुपहिष्यति तङ्कोपनविकवे सकस्य वा देवानमिन्दस्य ध्वजाङ्गं उल्लोकयतां वरुणस्य वा देवराजस्य ध्वजाङ्गं उल्लोकयतां ईशानस्य वा देवराजस्य ध्वजाङ्गं उल्लोकयतां यं भविष्यति भयं वा चं हि तत्तं वा लोमहं सुवासोपहियेतापि नोऽपि पहियेत तं किस्येतु सको विकवे देवानमिन्दु अवीतरागो अवीतदोषो अवीतमो विरुचं मे उत्रासि पलायेति अहं चखो विकवे एवं वदामि सचे तुम्हाकं विकवे अरण्यगतानं वा रुखमूलगतानं वा शून्यागारगतानं वा उपाध्येयभयं वा चं हि तत्तं वा लोमं सोवाममेव तस्मिन् समये अनुसरेयाथ इति पिशो भगवा अर्हं सम्मासंबुद्धो विजाचरण संपन्नो सुगतो लोकविदो अनुत्तरो पुरिष धम्म सारते सत्था देव मनुषानं बुद्धो भगवाति ममन्यो विकवे अनुसृतं यं भविष्यति भयं वा चं हि तत्तं वा लोमहं सुवासोपहिष्यति नो चे मं अनुसरेयात् अत धम्मं अनुसरेयात् स्वाकातो भगवता धम्मो
සන්දිට්ටිකෝ අකාලිකෝ ඒ පාසිකෝ ඕපනයිකෝ පච්චත්තං වේදිතබ්බෝ විඤ්ඤූයිතේ ධම්මං නිවෝ භික්ඛවේ අනුස්සරතං යං භවිස්සතේ භයං වා චම්මි තත්තං වා ලෝමහං සෝ වා සෝ පහිස්සති නොචේ ධම්මං අනුස්සරෙයාත අත සංගං අනුස්සරෙයාත සුපටිපන්න භගවතෝ ශාවක සංඝෝ උජ්ජුපටිපන්න භගවතෝ ශාවක සංඝෝ ඥායපටිපන්න භගවතෝ ශාවක සංඝෝ සාමීති පටිපන්න භගවතෝ ශාවක සංඝෝ යදිදං චත්තාරේ පුරිස යුගානේ අට පුරිස පුද්ගලා ඒස භගවතෝ ශාවක සංඝෝ ආහුනෙයෝ පාහුනෙයෝ දක්කනෙයා අංජලි කරනිය අනුත්තරම් පුඤ්ඤක්කිත්තං ලෝකස්සාති සංගම්යෝ භික්ඛවේ අනුස්සරතං යං භවිස්සති භයං වා චම්හි තත්තං වා ලෝමහං සෝ වා සෝ පයිස්සති තං කිස්සේතු තථාගතෝ භික්ඛවේ අරහං සම්මා සම්බුද්ධෝ වේතරාගෝ වීතදෝසෝ වීතමෝ අභිරු අච්චම්හි අනුත්‍රාසි අපලායේති ඉදමවෝච භගවා ඉදං වත්වා සුගතෝ අතාපරං ඒතදවෝච සත්තා අරඤ්ඤේ රුක්ඛ මූලේවා සුඤ්ඤාගාරේව භික්ඛවෝ අනුස්සරේත සම්බුද්ධං භයං තුම්හාක නොසියා නොචේ බුද්ධං සරේයාත ලෝකජෙට්ටං නරසභං අත ධම්මං සරේයාත නියානිකං සුදේසිතං නොචේ ධම්මං සරේයාත නියානිකං සුදේසිතං අත සංඝං සරේයාත පුඤ්ඤක්කෙත්තං අනුත්තරං ඒවං බුද්ධං සරං තානං ධම්මං සංගංච භික්ඛවෝ භයං වා චම්මි තත්තං වා ලෝමහං සෝ නයස්සතේති ඒතේන සච්ච වජ්ජේන පාතු තං රතනත්තයං ඒතේන සච්ච වජ්ජේන සබ්බ රෝගෝ විනස්සතු ඒතේන සච්ච වජ්ජේන හෝතු තේ ජය මංගලං.
एवं मे सुतं एकं समयं भगवा सावत्यं व्यारति जेत वने अनाथ पिंडिकस आरामे तत्र को भगवा बिकु आमंते से बिखवोते भदंते तिते बिको भगवतो पच्चासु भगवा एतद्वोचा भूतपूर्वं बिकवे देवा सुरसंगामो समुपबुल्लो अहोसि अथ को बिकवे वको देवानमिन्दो देवे तावतिं से आमंते से सचे मारिसा देवानं संगाम गतानं उपज्जय भयंवा चम्मितात्तंवा लोमहंसोवा ममेव तस्मिन् समये धजगंगुल्लोकेयात ममन्निवो धजगंगुल्लोकयतं यं भविष्यति भयंवा चम्मितात्तंवा लोमहंसोऽसोपयिष्यति नोचे मे धजगंगुल्लोकेयात अथ प्रजापतिस् देवराजस् धजगंगुल्लोकेयात प्रजापतिस् हिवो देवराजस् धजगंगुल्लोकयतम् यं भविष्यति भयंवा चम्मितात्तंवा लोमहंसोऽसोपयिष्यति नोचे प्रजापतिस् देवराजस् धजगंगुल्लोकेयात अत वरुणस् देवराजस् धजगंगुल्लोकेयात वरुणस् इवो देवराजस् धजगंगुल्लोकयतं यं भविष्यति भयंवा चम्मितात्तंवा लोमहंसो वासु पयिष्यति नोचे वरुणस् देवराजस् धजगंगुल्लोकेयात अथ ईशानस् देवराजस् धजगंगुल्लोकेयात ईशानस् इवो देवराजस् धजगंगुल्लोकयतं यं भविष्यति भयंवा चम्मितात्तंवा लोमहंसोऽसोपयिष्यति तं को पणबिकवे सकस्वा देवानमिन्दस् धजगंगुल्लोकयतं वरुणस् वा देवराजस् धजगंगुल्लोकयतं ईशानस् वा देवराजस् धजगंगुल्लोकयतं यं भविष्यति भयंवा चम्मितात्तंवा
लोमहं सुवासो पहिएतापि नोपि पहिएत तं किस्सेतु सको भिक्खवे देवानमिन्दु अवेत रागो अवेत दोसो अवेत मोह बेरुच्चम्मे उत्रासे पलायेते अहं चक्खो भिक्खवे एवं वदामि सचे तुम्हाकं भिक्खवे अरण्यगतानं वा रुक्खमूलगतानं वा शून्यागारगतानं वा उपाध्येयभं वा संहितत्तं वा लोमांसो वा ममेव तस्मिन् समये अनुसरेयाथ इति पिसो भगवा अरहं सम्मा संबुद्धो विद्याचरण संपन्नो सुगतो लोकविदो अनुत्तरो पुरिस धम्म सारते सत्था देव मनुष्यानं बुद्धो भगवाति ममन्यो भिक्खवे अनुसृतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पयेष्यति नो चे मं अनुसरेयात् अत धम्मं अनुसरेयात् स्वाकातो भगवता धम्मो संदिट्टिको अकालिको ए पासिको ओपनैको पाचातं वेदितब्बो विन्योयिते धम्मं इवो भिक्खवे अनुसरतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पहिष्यति नो चे धम्मं अनुसरेयात् अथ संगं अनुसरेयात् सुपटिपन्नो भगवतो सावक संगो उजुपटिपन्नो भगवतो सावक संगो न्यायपटिपन्नो भगवतो सावक संगो सामीतिपटिपन्नो भगवतो सावक संगो यदिदं चत्तारे पुरिषयुगाने अट्ट पुरिष पुग्गला एव भगवतो सावक संगो आहुनेयो पाहुनेयो दक्खिनेयो अंजलि करनीयो अनुत्तरं पुण्यकृतं लोकस्सति संगम्यो भिक्खवे अनुसरतं यं भविष्यति भयं वा चम्हितत्तं वा लोमहं सुवासो पयेष्यति तं किस्सेतु।
තථාගතෝ භික්ඛවේ අරහං සම්මා සම්බුද්ධෝ විතරාගෝ විතදෝසෝ විතමෝ අභිරු අච්ඡම් හි අනුත්‍රාසි අපලායේති ඉදමවෝච භගවා ඉදං වත්වා සුගතෝ අතාපරං ඒතදවෝච සත්තා අරඤ්ඤේ රුක්ඛ මූලේවා සුඤ්ඤාගාරේව භික්ඛවෝ අනුස්සරේත සම්බුද්ධං භයං තුම්හාක නොසියා නොචේ බුද්ධං සරේයාත ලෝකජෙට්ටං නරසභං අත ධම්මං සරේයාත නියානිකං සුදේශිතං නොචේ ධම්මං සරේයාත නියානිකං සුදේශිතං අත සංඝං සරේයාත පුඤ්ඤක්කෙත්තං අනුත්තරං ඒවං බුද්ධං සරං තානං ධම්මං සංඝං ච භික්ඛවෝ භයං වා චම්මි තත්තං වා ලෝමහං සෝ නයස්සති ඒතේන සච්ච වජ්ජේන පාතු තං රතනත්තයං ඒතේන සච්ච වජ්ජේන සබ්බ රෝගෝ විනස්සතු ඒතේන සච්ච වජ්ජේන හෝතු තේ ජය මංගලං